श्री कालिकायां देवी षट्कम्। अम्बा शशिबिम्बवदने कम्बुग्रीवे कठोरकुचकुम्भे अम्बरसमानमध्ये शम्बररिपुवैरिदेवी मां पाहि। कुन्दमुकुलाग्रदन्तां कुङ्कुमपङ्केन लिप्तकुचभाराम् आनीलनीलदेहामम्बाम् अखिलाण्डनायकीं वन्दे। सरिगमपधनिस तां तां वीणासङ्क्रान्तचारुहस्तां तां शान्तां मृदुलस्वान्तां कुचभरतां तां नमामि शिवकान्ताम्। हरटतटघटिकजूटिताडी ततालीकपालताटङ्काम् वीणावादनवेलाकम्पित शिरसं नमामि मातङ्गीम्। वीणारसानुषङ्गं विकचमदामोदमाधुरीभृङ्गम् करुणापूरितरङ्गं कलये मातङ्गकन्यकापाङ्गम्। दयामानदीर्घनयनां देशिकरूपेण दर्शिताभ्युदयम् वामकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे। माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। इति श्रीकालिकायां देवी षट्कम्।